వాకర్తావివ సంప్రక్తో వాకర్త ప్రతిపక్తయే జగదపితరో వందే పార్వతీ పరమేశ్వరో. తిరుపతి శ్రీ కపిలేశ్వర స్వామివారి ఆలయం రుద్రహోమం ఈరోజు రెండవ రోజుగా జరుగుతున్నది. ఈరోజు స్వామివారు అర్ధనారీశ్వర స్వామివారి అనుగ్రహంతో భక్తులందరినీ అనుగ్రహిస్తున్నారు. రెండవ రోజుగా త్రిశతి నామార్చన రుద్రహోమం కూడా జరుగుతున్నది. ఈ ఒక రుద్రహోమాన్ని దర్శించేవారు వినేవారు అందరికీ కూడా సకల సౌభాగ్యము లభిస్తుందని పురాణ ఇతిహాసాలు చెప్తున్నాయి. శరీరంలో ఉండేటివి అవయాలంతా కూడా సక్రమంగా పనిచేస్తూ శరీర ఆరోగ్యంగాను సకల దోష పాప విముక్తిగాను రుద్రహోమం జరుగుతున్నది. ఈ ఒక రుద్రహోమాన్ని వీక్షించి భక్తులందరూ కూడా అనుగ్రహం పొందవలసిందిగా కోరుతున్నాము. ఇప్పుడు గణపతి పూజ పుణ్యాహవాచనం అంతా కూడా జరిగి రుద్రనామ పూజ హోమము జరగబోతున్నది. ఓం నమ శివాయ. హర నమః పార్వతీపతయే హర హర మహాదేవ. దేవదేవ జగన్నాథ జగదానందకారణ తవాధ్వర ప్రవర్తోహం అనుజ్ఞాం దేహి మే ప్రభో. వేదికోపరి మండపం నిరీక్ష్య వేద్యాస్తంభచతుష్టయే ధర్మాదీనభ్యర్చ్య ద్వాదశస్తంభేషు వైకర్తదాదీన్ సంపూజ్య వేదికాయాం పృథ్వీతత్వాద్ నమః स्तंभेषु अप्तत्वाय नमः हस्तेषु तेजस्तत्वाय नमः वंशेषु वायुतत्वाय नमः तृणेषु आकाशत्वाय नमः विधानेषु चन्द्राय नमः तरंगेषु जाह्नव्यै नमः तर्पणेषु सूर्याय नमः गर्भमालायां वासुकिने नमः मध्यन्तराले प्रागाद्यष्टस्थित अष्टमङ्गलेषु अष्टमङ्गलेभ्यो नमः शाल्यां वसुन्धराय नमः तण्डुले बुधगाय नमः तिले अनलाय नमः राजे प्रभञ्जनाय नमः गर्भे आकाशाय नमः अधकूर्मशिलासीनां क्षीरोदसित विग्रह मौलोबीजां गुराकारां वरदां भयप्रदां पाशाङ्कुशधरां शक्तिं क्रियामाधाररूपिणी ओं ह्रीं आधारशक्ति नमः ओं महामनन्ताय नमः ओं महावासुकिने नमः ओं दक्षकाय ओं नमः महागार्गोटकाय नमः ओं शङ्खपालाय ओं नमः महाङ्गुलिकाय नमः ओं पद्माय ओं नमः महापद्माय नमः ओं महामनन्तासनाय नमः ओं महाधर्माय नमः ओं ज्ञानाय ओं नमः महावीराज्याय नमः ओं ऐश्वर्याय नमः ओं महाधर्माय नमः ओं अज्ञानाय ओं नमः महावीराज्याय नमः ओं मनीश्वर्याय ओं नमः राजसाय नमः ओं तामसाय ओं नमः सात्विकाय नमः ओं सिंहासनाय ओं नमः हृदयुगाय नमः ओं त्रेतायुगाय नमः ओं द्वापरयुगाय नमः ओं कलियुगाय ओं नमः अव्यक्ताय नमः ओं नियतते नमः ओं कालाय नमः ओं कलादि नमः ओं केशवाय नमः ओं अधश्चदनाय ओं नमः ऊर्ध्वचदनाय नमः योगासनाय ओं नमः गन्धाय नमः ओं बीजाय नमः ओं अङ्कुराय नमः नालाय नमः ओं गण्डकेभ्यो नमः कलेभ्यो नमः ओं केसरेभ्यो नमः ओं कर्णिकादि नमः ओं बीजेभ्यो नमः ओं पद्माय नमः पूर्वाधीशान्ततलकेसरेषु ओं वामादि नमः ओं ज्येष्ठादि नमः ओं रौद्रे नमः ओं काल्जी नमः ओं कलविकरञ्जी नमः फलविकरञ्जी नमः ओं फलप्रमथञ्जी ओं नमः सर्वभूतदमन्यै नमः राजामीशाने मनोन्मन्यै नमः ओं पद्मासनाय नमः दलाग्रवर्ते ओं महां सूर्यमण्डलाय नमः सूर्यमण्डलाधिपतये वो महां ब्रह्मणे नमः केसराग्रवर्ते ओं महां सोममण्डलाय नमः मण्डलाधिपतये वो महां विष्णवे नमः कर्णिकाग्रवर्ते ओं महामन्यमण्डलाय नमः मण्डलाधिपतये वो महां रुद्राय नमः कर्णिका मध्ये ओं महां शक्तिमण्डलाय नमः मण्डलाधिपतये वो महां ईश्वराय नमः विमलासनाय नमः विमलासनस्योर्ध्वे ओं महां हों कपिलेश्वर शिवासनाय नमः ओं हौं कपिलेश्वर शिवमूर्तये नमः अस्यां मूर्तौ मूर्धमुख हृद्गुह्य पादादि सर्वाङ्गेषु
न्यासादिकं विधाय ఓం హోం ఈశానమూర్ధాయ నమః మూర్ధిని ॐ ह्रीं तत्पुरुषवक्त्राय नमः वक्त्रे ఓం అఘోర హృదయాయ నమః హృదయే ॐ ह्रीं वामदेवगुह्याय नमः नाभो ఓం సద్యోజాతమూర్తయే నమః పాదయోః ॐ ॐ ईशानमूर्धाय नमः ऊर्ध्वमूर्ध्नि ఓం హేం తత్పురుషమూర్ధాయ నమః పూర్వమూర్ధిని ॐ ॐ अघोरमूर्धाय नमः दक्षिणमूर्ध्नि వామదేవమూర్ధాయ నమః ఉత్తరమూర్ధిని ॐ ह्रीं सद्योजातमूर्धाय नमः पश्चिममूर्ध्नि ఓం ఈశానభక్త్రాయ నమః ఊర్ధ్వభక్త్రే ॐ ह्रीं तत्पुरुषवक्त्राय नमः पूर्ववक्त्रे ఓం అఘోరభక్త్రాయ నమః దక్షిణభక్త్రే ह्रीं वामदेववक्त्राय नमः उत्तरवक्त्रे ఓం సద్యోజాతభక్త్రాయ నమः పశ్చిమభక్త్రే ॐ ॐ शाञ्जदीतकलाजी नमः मूर्ध्नि ఓం హైం శాంతికలాజీ నమః భక్త్రే ॐ ह्रूं विद्याकलाजी नमः हृदये ఓం హ్రీం ప్రతిష్టాకలాజీ నమః నామో ॐ ह्रां निवृत्तिकलाजी नमः पादयोः ఓం హాం హోం కపిలేశ్వర శివాయ నమः సర్వాంగేషు విన్యస్య देवं ध्यायेत् నానేన సకలో విజ్ఞేయో నిష్కల శివః क्षुद्यादिकुटिलाभ्रान्त मन्त्रसिंहासनस्थितम् స్ఫటిక సంకాసం ద్వాత్రింశల్లక్షణాన్వితం पद्मासनस्थं पञ्चास्यं प्रतिवक्त्रं त्रिलोचनम् క్రియే చ విశాలాక్షం జ్ఞానచంద్రకలాన్వితం धवलेशानवदनं पीतं तत्पुरुषार्णव కృష్ణాఘోరముఖోపేతం రక్తాభోత్తరవక్త్రకం सुश्वेदं पश्चिमासीकं सद्योजातं समूर्तिनम् నాగోపవీతినం శాంతం జటాకంఠేందుమండితం शक्त्यशीशूलकट्वाङ्ग वरव्यग्रकराम्बुजम् దక్షిణే చాదవామేతో డమరం బీజపూరకం नागाक्षसूत्रनीलाब्जं बिभ्राणं पञ्चभिः करैः హారకుండల కేయూరైః ముద్రికాభిలలంకృతం सञ्चिन्त्य मूर्तेर्वरि शक्तिमातृविजृम्भनम् కుంభాకారోపమర్దేన భావనే కుంభతాం త్యజేత్ ॐ हां ॐ विद्यादेहाय नमः నేత్రేభ్యో నమః पुष्पैः अञ्जलिमापूर्य మూలమంత్రం मेधादिकलोपेत ప్రచండమార్తాండోపపం पूरकपूर्वम् బ్రహ్మాది కారణ త్యాగక్రమేణ द्वादशान्तमुच्चार्य వేదాంతముచ్చరన్ सर्वकर्तार నిష్కలం विभो జ్ఞానానందమయం स्वरूपप्रकाशं सञ्चिन्त्य సంపదీభూతః क्रमेण ద్వాదశాంతాత్ पतङ्गपिङ्गाभ लाटे अवतार्य చంద్రకోటి సదృశం निर्यत्सुधा पिण्डपाण्डुरित మండలం ధ్యాత్వా प्राणप्रवाहवर्त्मना विनिर्गत्य అంజలీగతం విచింత్య लक्षमूर्तो आवाहिन्या सद्यो जातेन आवाह्य పాపిన్యా వామదేవేన సంస్థాప్య सन्निधान्या घोरेण सन्निधाप्य తురయా తత్పురుషేణ నిరుధ్య तर्जनीभ्याम् ईशानेनावकुण्ठ्य శిరోదార్ఘ్యం దత్వా स्वागतं ते महादेव इति विज्ञाप्य తత్స సుస్వాగతం దేవేనోక్తం విభావ్య स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् తావత్వం ప్రీతిభావేన కుంభేస్మిన్ సన్నిధిర్భవ सुप्रीतो भव సుప్రసన్నో భవ वरदो भव కపిలేశ్వర శివాయ ప్రసీద ప్రసీద स्वागतार्घ्यं दत्त्वा ఆదికరాంతస్థానేషు ओमामृतयाय नमः ఓం హ్రీం శిరసే స్వాహ ॐ ॐ शिखाजी वषटे ఓం హైం కవచాయ ॐ ॐ नेत्रेभ्यो वोषटे ఓం హహస్రాయ ఫట్ मूलेन एकत्वं विभाव्य అస్త్రేణ సంరక్ష్య कवचेनावकुण्ठ्य ముద్రా మహాముద్రజా పరమీకృత్య पञ्चमुखी मुद्रां प्रदर्श्य నమోంతమూలేన పాదయోః పాద్యం सुधान्तेन मुखे आचमनव వాహాంతేన శిరసి అర్ఘ్యం దత్వా ओषडन्तेन पुष्पदूर्वाक्षदादीन् दद्यात् మానసాభిషేకం విధాయ अर्घ्योदकबिन्दुना संस्नाप्य సూక్ష్మవాససా నిమృజ్య चन्दनाक्षत శ్రీ పుష్ప हेमगोपेन ముఖలోపవీత विचित्रवस्त्राणि కుండలాద్యాభరణాని मनसा भक्त्या च निवेद्य పుష్పాంజలిత్రయేన అభ్యర్చ్య ॐ महामात्मतत्त्वाधिपतये कपिलेश्वर शिवाय नमः ఓం మహాం విద్యాతత్వాధిపతయే కపిలేశ్వర శివాయ నమః ॐ मां शिवदत्त्वाधिपतये कपिलेश्वर शिवाय नमः ఇంద్రాదిభిః पुष्पधामादिभिः అలంకృత్య वस्त्रेण घण्टां वादयन् మనోరథ ముద్రాం దర్శయిత్వా लयस्थाने ॐ ॐ ईशानमूर्धादिभ्यो नमः స్థానే ఓం హ్రీం మనోన్మన్యాసనా ॐ ह्रीं मनोन्मणिमूर्तये नमः इन्दुनि भवेदकरवह्निनयनं स्यात् पङ्कजवराभय जपाक्षसरयुक्तम् अङ्गैमभूषणविचित्रणयनं स्यात् తుంగమగుడోజ్వల మనోన్మణి స్వరూపం మనోన్మన్యై నమః ఆవాహ్య అర్ఘ్యం దత్వా భోగాంగ పూజార్థం ప్రార్థ్యే ప్రథమావరణే ఓం ఈశానమూర్ధాయ నమః ఓం హేం తత్పురుషవక్త్రాయ నమః అఘోర హృదయాయ ఓం నమః హీం వామదేవ గుహ్యాయ నమః సద్యోజాతమూర్తయే ఓం నమః హౌం నేత్రేభ్యో నమః ఓం హృదయాయ నమః ఓం హ్రీం శిరసే నమః ఓం శిఖాయ నమః ఓం హ్రీం కవచాయ నమః ఓం సహస్రాయ నమః ఏతానే శివవతే ఆవాహనే స్థాపనే సన్నిధాన సన్నిరోధనే
पूजन पाद्ये आचमने अर्घ्ये पुष्पदानादिभिः अष्टभिः संस्कारैः संस्कृत्य पूजयेत् ब्रह्मणाधेनो त्रिशूल मकर शृङ्गाग्रे नाम नमस्कार मुद्रां दर्शयित्वा मूलेन पुष्पाञ्जलिं दत्त्वा सर्वेषां शिवेन सार्धमैक्यं भावयेत् द्वितीयावरणे अष्टकुम्भेषु ओमहामनन्ताय ओम नमः सूक्ष्माय नमः शिवोत्तमाय ओम नमः एकनेत्राय नमः एकरुद्राय ओम नमः त्रिमूर्तये नमः श्रीकण्ठाय ओम नमः शिखण्डिने नमः पूज्य अथ तृतीयावरणे ओम नन्दिने नमः महाकालाय ओम नमः भृङ्गिने नमः विनायकाय ओम नमः वृषभाय नमः स्कन्दाय ओम नमः देव्यै नमः चण्डेश्वराय नमः चतुर्थावरणे ओम इन्द्राय नमः भग्नदे नमः ओम यमाय नमः निरुतदे ओम नमः वरुणाय नमः वायवे ओम नमः कुबेराय नमः ईशानाय ओम नमः ब्रह्मणे नमः विष्णवे नमः पंचमावरणे ओम वज्राय नमः शक्तदे ओम नमः दण्डाय नमः खड्गाय ओम नमः पाशाय नमः ध्वजाय नमः ओम गदायै नमः त्रिशूलाय ओम नमः पद्माय नमः चक्राय नमः एतेषां पञ्चासने पञ्चमावरणे सहिताय साङ्गाय सायुधाय सुशक्तये सपरिवाराय सर्वालङ्कारभूषिताय ओम हां हों कपिलेश्वर शिवाय नमः पुनर्मूलेनाभ्यर्च्य अर्घ्यं दत्त्वा प्रार्थ्य अर्घ्याम्बुना कुम्भवस्त्रेण सम्प्रोक्ष्य कवचेनावकुञ्च्य ओं नमो भगवते महादेवरुद्राय नमः ओं नमो भगवते हररुद्राय नमः ओं नमो भगवते रुद्ररुद्राय नमः ओं नमो भगवते शङ्कररुद्राय नमः ओं नमो भगवते नीललोहितरुद्राय नमः ओं नमो भगवते ईशानरुद्राय नमः ओं नमो भगवते विजयरुद्राय नमः ओं नमो भगवते भीमरुद्राय नमः ओं नमो भगवते देवदेवरुद्राय नमः ओं नमो भगवते भवोद्भवरुद्राय नमः ओं नमो भगवते कपालीशरुद्राय नमः एकादश रुद्रदेवताभ्यो नमः आवाह्य सम्पूज्य हस्ते पुष्पाञ्जलिपुटो भूत्वा सम्यक् प्रार्थ्य देवदेव जगन्नाथ जगदानन्दकारण त्रिशति नामार्चन प्रवृत्तोऽहम् अनुज्ञां देहि शङ्कर त्रिशाखैर्बिल्वपत्रैश्च क्षेत्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् ॐ नमो हिरण्यवाहवे नमः सेनान्ये नमः दिशाञ्च पतये नमः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः पशूनां पतये नमः नमः सस्मिञ्जराय नमः त्रिशीमते नमः पथीनां पतये नमः नमो बभृताय नमः दिव्याधिने नमः अन्नानां पतये नमः नमो हरिकेशाय नमः उपवीतिने नमः पुष्टानां पतये नमः नमो भवस्य हेत्यै नमः जगतां पतये नमः नमो रुद्राय नमः आतताविदे नमः क्षेत्राणां पतये नमः नमः सूराय नमः अहन्त्याय नमः वनानां पतये नमः नमो रोहिताय नमः सपतये नमः वृक्षाणां पतये नमः नमो मन्त्रिणे नमः वाणिजाय नमः कक्षाणां पतये नमः नमो भुवन्तये नमः वारिमस्कृताय नमः
ओषधीनां पतये नमः नम उच्चैर्घोषाय नमः आक्रन्दयते नमः पत्नीनां पतये नमः नमः कृत्स्नवीताय नमः धावते नमः सत्त्वनां पतये नमः नमः सहमानाय नमः निर्व्याधिने नमः आव्याधिनीनां पतये नमः नमः ककुभाय नमः निषङ्गिने नमः स्त्रीणानां पतये नमः नमो निषङ्गिने नमः ईशुधिमते नमः तस्कराणां पतये नमः नमो वञ्चते नमः परिवञ्चते नमः स्थायूनां पतये नमः नमो निचेरवे नमः परिचराय नमः अरण्यानां पतये नमः नमस्त्रगावेभ्यो नमः जिघागुंसभ्यो नमः मुष्णदां पतये नमः नमो सिमद्भ्यो नमः नक्तञ्जलभ्यो नमः प्रकृन्दानां पतये नमः नम उष्णीषिणे नमः गिरिचराय नमः कुलुञ्चानां पतये नमः नम इषुमद्भ्यो नमः धन्वादिभ्यश्च नमः वो नमः नम आतन्वानेभ्यो नमः प्रतिदधानेभ्यश्च नमः वो नमः नम आयच्छद्भ्यो नमः विसृजद्भ्यश्च नमः ओ नमः नमोऽस्यद्भ्यो नमः विद्यद्भ्यश्च नमः वो नमः नासीनेभ्यो नमः शयानेभ्यश्च नमः वो नमः नमः स्वपद्भ्यो नमः जाग्रद्भ्यश्च नमः वो नमः नमस्तिष्ठद्भ्यो नमः धावद्भ्यश्च नमः वो नमः नमः सभाभ्यो नमः सभापतिभ्यश्च नमः वो नमः नमो अश्वेभ्यो नमः अश्वपतिभ्यश्च नमः वो नमः याधिभ्यो नमः निवेद्यन्तेभ्यश्च नमः वो नमः नम उगणाभ्यो नमः ऋगुर्हतेभ्यश्च नमः वो नमः नमो गृत्सेभ्यो नमः गृत्सपदेभ्यश्च नमः वो नमः नमो व्रातेभ्यो नमः व्रातपतेभ्यश्च नमः वो नमः नमो गणेभ्यो नमः
गणपतिभ्यश्च नमः वो नमः नमो विरूपेभ्यो नमः विश्वरूपेभ्यश्च नमः वो नमः नमो मृद्भ्यो नमः क्षुल्लकेभ्यश्च नमः वो नमः नमो रथेभ्यो नमः अरथेभ्यश्च नमः वो नमः नमो रथेभ्यो नमः रथपतिभ्यश्च नमः वो नमः नमः सेनाभ्यो नमः सेनानेभ्यश्च नमः वो नमः नमः क्षत्रुभ्यो नमः सङ्ग्रहेतृभ्यश्च नमः वो नमः नमो दक्षाभ्यो नमः रथकारेभ्यश्च नमः वो नमः नमः कुलालेभ्यो नमः कर्मालेभ्यश्च नमः वो नमः नमः पुञ्जिष्टेभ्यो नमः निषादेभ्यश्च नमः वो नमः नमः ईशकृद्भ्यो नमः धन्वकृद्भ्यश्च नमः वो नमः नमो मृगयुभ्यो नमः श्वरेभ्यश्च नमः वो नमः नमः श्वभ्यो नमः श्वपतिभ्यश्च नमः वो नमः नमो भवाय च नमः रुद्राय च नमः नमः शर्वाय च नमः पशुपतये च नमः नमो नीलग्रीवाय च नमः श्रीकण्ठाय च नमः नमः कपर्दिने च नमः व्यक्तकेशाय च नमः नमः सहस्राक्षाय च नमः शतधन्वने च नमः नमो निशिषाय च नमः शितिविष्टाय च नमः नमो मेढष्टमाय च नमः इषुमते च नमः नमो ह्रस्वाय च नमः वामनाय च नमः नमो बृहते च नमः वर्षीयसे च नमः नमो वृद्धाय च नमः संवृद्धने च नमः नमो अग्निराय च नमः प्रथमाय च नमः नम आशवे च नमः अजिराय च नमः नमः शीघ्रियाय च नमः श्रीभ्याय च नमः नम ऊर्व्याय च नमः अवस्वन्याय च नमः नमः स्रोतस्याय च नमः द्वीप्याय च नमः नमो ज्येष्ठाय च नमः कनिष्ठाय च नमः नमः पूर्वजाय च नमः अपरजाय च नमः नमो मध्यमाय च नमः अपगल्भाय च नमः नमो जघन्याय च नमः बुद्धियाय च नमः नमः सोऽभ्याय च नमः प्रतिसर्याय च नमः नमो याम्याय च नमः क्षेम्याय च नमः नमो उर्वर्याय च नमः खल्याय च नमः नमः श्लोक्याय च नमः अवसान्याय च नमः
नमो वन्याय च नमः कक्ष्याय च नमः नमः श्रवाय च नमः प्रतिश्रवाय च नमः नमः आशुषेणाय च नमः आशुरथाय च नमः नमः शूराय च नमः अवभिन्दते च नमः नमो वर्मिणे च नमः वरोधिने च नमः नमो बिल्विने च नमः कवचिने च नमः नमः श्रुताय च नमः श्रुतसेनाय च नमः नमो दुन्दुभ्याय च नमः आहनन्याय च नमः नमो धृष्णवे च नमः प्रमृषाय च नमः नमो दूताय च नमः प्रहिताय च नमः नमो निषङ्गिणे च नमः ईशुधिमते च नमः नमस्तीक्ष्णेशवे च नमः आयुधिने च नमः नमः स्वायुधाय च नमः सुधन्वने च नमः नमः श्रुत्याय च नमः पथ्याय च नमः नमः काट्याय च नमः नीत्याय च नमः नमः सोद्याय च नमः सरस्याय च नमः नमो नाद्याय च नमः वैशन्दाय च नमः नमः कोप्याय च नमः अवत्याय च नमः नमो वर्ष्याय च नमः अवर्ष्याय च नमः नमो मेघ्याय च नमः विद्युत्याय च नमः नमः ईद्रियाय च नमः आतप्याय च नमः नमो वात्याय च नमः रेश्म्याय च नमः नमो वास्तव्याय च नमः वास्तुपाय च नमः नमः सोमाय च नमः रुद्राय च नमः नमस्ताम्राय च नमः अरुणाय च नमः नमः शङ्गाय च नमः पशुपतये च नमः नमो उग्राय च नमः भीमाय च नमः नमो अग्रे वधाय च नमः दूरे वधाय च नमः नमो हन्त्रे च नमः हनीयसे च नमः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः नमस्ताराय नमः नमः शम्भवे च नमः मयोभवे च नमः नमः शङ्कराय च नमः मयस्कराय च नमः नमः शिवाय च नमः शिवतराय च नमः नमस्तेभ्याय च नमः कोल्याय च नमः नमः पार्याय च नमः अपार्याय च नमः नमः प्रतरणाय च नमः उत्तरणाय च नमः नमः आचार्याय च नमः आराध्याय च नमः नमः शश्व्याय च नमः फेन्याय च नमः नमः सिकत्याय च नमः प्रवाह्याय च नमः नमः हिरण्याय च नमः प्रपथ्याय च नमः नमः किगोषयाय च नमः क्षयनाय च नमः नमः कपर्दिने च नमः पुलस्तये च नमः नमो गोष्ठ्याय च नमः गृह्याय च नमः नमस्तल्प्याय च नमः गेह्याय च नमः नमः काट्याय च नमः गह्वरेष्ठाय च नमः नमो हृदयाय च नमः निवेश्याय च नमः नमः पागुंसव्याय च नमः
रजस्याय च नमः नमः शुष्क्याय च नमः हरित्याय च नमः नमो लोप्याय च नमः उलप्याय च नमः नम ऊर्व्याय च नमः सूर्म्याय च नमः नमः पर्ण्याय च नमः पर्णशद्याय च नमः नमो बगुरमाणाय च नमः अभिघ्नते च नमः नमः आखिलते च नमः प्रखिलते च नमः नमो वो नमः किरीटेभ्यो नमः देवानागोहृदयेभ्यो नमः नमो विक्षीणकेभ्यो नमः नमो विजिन्वत्केभ्यो नमः नमायहरेभ्यो नमः नमामीवत्केभ्यो नमः गणपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम् हर हर नमः पार्वतीपतये हर हर महादेव श्री कपिलेश्वर परशिवाद नमः दिव्यचरणारविन्दयोः लोकक्षेमार्थं त्रिशति नामार्चन बिल्वपूजां समर्पयामि। ओं धूरसि धूर्वधूर्वन्तं धूर्वदं योऽस्मान् धूर्वतितं धूर्वजं भजं धूर्वा महाधूपमाग्राम्य बुद्धीभ्यः स्वजातवेदो भग्नन्निर्वृतिं मम वसोतिश्च मह्यमावह जीवनं च दिशो दिश दीपं प्रदर्श्य भूकीफलसमायुक्तं नागवल्लीतलैर्युतं मुक्ताचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् एतत्सर्वम् अमृतोपकारं निवेद्यानन्तरम् आचमनीयं समर्प्य समस्तोपचारार्थे कर्पूरज्योतिः पर्याप्य अनन्तराजाय सर्वस्तोपाधिदात्रमुत्तममहर्भवति सर्वस्याप्यै सर्वस्य चित्यै सर्वदेवतेनाप्नोति सर्वं जगति हर नमः पार्वतीपतये हर हर महादेव। गुह्यादिगुह्यगोप्तात्वं गृहाणात्पत्रितं जपं सिद्धिर्भवतु मे देव त्वत्प्रसादात् महेश्वर समर्प्य प्रार्थ्य देवदेव जगन्नाथ जगदानन्दकारण अग्निकार्यप्रवर्तोऽहम् अनिज्ञां देहि मे प्रभो।
देवं प्रार्थ्य ओम देवदेव जगन्नाथ जगदानंदकारणे अग्निकार्य प्रवृत्तोहम अनुज्ञां देहि मे प्रभो अनुज्ञां श्रावजेत् अर्घ्यां पुनः कुंडं संप्रोक्ष्य निरीक्षणे प्रोक्षणे ताडने अभ्युक्षणादि चतुसंस्कारैः संस्कृत्य वह्नि मध्ये ओम आज्ञासनाय नमः ओम हां ह्रूं शिवाग्निमूर्तये नमः पद्मस्थं मंजवक्त्रं दशभुजसहितं रक्तवर्णं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं सव्यभागे वहन्तं नागं वासं च घण्टां प्रणय उदवः साङ्गुशं वामभागे स्वाहे स्वाहा सुधाभ्यां सकलपरिवृतं कुण्डमध्ये शिवाग्निरे नमः आवाह्य आवाहनादिकं विधाय अर्घ्यं दत्त्वा वह्निरक्षार्थं पूर्वादिमेकलासु पूर्वे ब्रह्मणे नमः पश्चिमे विष्णवे नमः दक्षिणे रुद्राय नमः उत्तरे ईश्वराय नमः विष्टरेषु इंद्राय नमः अग्नरे नमः यमाय नमः निरुद्धरे नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः विष्णवे नमः संपूज्य अर्घ्यं दत्त्वा सुरुक्सुर्वो निरीक्षणे प्रोक्षणे ताडने अभ्युक्षणादि चतुसंस्कारे संकृत्य शुचिशक्तरे नमः सर्वे शंभवे नमः शिवशक्तिभ्यां नमः संपूज्य आज्यस्थाल्यां निरीक्षणे प्रोक्षणे ताडने अभ्युक्षणादि चतुसंस्कारे संकृत्य संविदया विमन्त्रय संरक्ष्य अवकुण्ठ्य धेनुमुद्रां प्रदर्श्य आहुतिं मुनेत् सद्यो जात वामदेवाभ्यां स्वाहा वामदेव अघोराभ्यां स्वाहा अघोरत्पुरुषाभ्यां स्वाहा तत्पुरुष ईशानाभ्यां स्वाहा सद्यो जात वामदेवाघोरत्पुरुष ईशानेभ्यः स्वाहा हिरण्या कनकाभ्यां स्वाहा कनकारक्ताभ्यां स्वाहा रक्ता कृष्णाभ्यां स्वाहा कृष्णा सुप्रभाभ्यां स्वाहा सुप्रभातिरक्ताभ्यां स्वाहा अतिरक्ता भूरूपाभ्यां स्वाहा हिरण्या कनकारक्ता कृष्णा सुप्रभातिरक्ता भूरूपेभ्यः स्वाहा अग्निविच्छिन्न प्रायश्चितार्थम् ओम हुम अघोरात्राय स्वाहा इति हुत्वा ओम हां ह्रूं शिवाग्नये स्वाहा आहुति दशकं हुत्वा मुखान्त पूर्णां विधाय ओम हां ह्रूं शिवाग्नये वौषट् इति हुत्वा वह्निं प्रार्थ्य अग्ने त्वम् ईश्वरं तेजः परमं पावनं यदाः तस्मात् प्रतिहृत्पद्मे संस्थाप्य दर्पयाम्यहम् अग्निहृत्पद्मे अर्घ्याम्ना संप्रोक्ष्य ओम ह्रीं आधारक्तरे नमः ओम अनंतासनाय नमः मां सिंहासनाय नमः मां योगासनाय नमः मां पद्मासनाय नमः मां विमलासनाय नमः मां कुटिलाशक्तरे नमः ओम हां ओम कपिलेश्वर शिवासनाय नमः ओम हां ओम कपिलेश्वर शिवमूर्तये नमः ओम ओम ईशानमूर्धाय नमः मूर्ध्नि मे तत्पुरुषवक्त्राय नमः वक्त्रे ओम हुं अघोर हृदयाय नमः हृदये ओम हिं वामदेवोक्त्याय नमः नाभो ओम हं सद्योजातमूर्तये नमः पादयोः ओम हं शान्तिदीतकलादि नमः मूर्ध्नि ओम ह्रीं शान्तिकलादि नमः वक्त्रे ओम ह्रूं विद्याकलादि नमः हृदये ओम ह्रीं प्रतिष्ठाकलादि नमः नाभो ओम ह्रां निवृत्तिकलादि नमः पादयोः कपिलेश्वर शिवाय नमः सर्वाङ्गेशमन्यस्य ध्यानं कुर्यात् क्षित्यादि कुटिलाप्रान्त मन्त्रसिंहासनस्थितं शुद्धस्फटिकसङ्काशं द्वात्रिंशल्लक्षणान्वितं पद्मासनस्थं पञ्चास्यं प्रतिवक्त्रं तुलोचनं क्रियेच्छाविशालाक्षं ज्ञानचन्द्रकलान्वितं धवलेशानवदनं पीतं तत्पुरुषारिणं कृष्णाघोरमुखोवेदं रक्ताभोद्रवक्त्रकं श्वेतं वस्यमासीकं सद्योजातं समूर्तिनं नागोपवीतिनं शान्तं जुडाखण्डेन्दुमण्डितं शक्तिशीशूलकट्वाङ्ग वरव्यग्रकराम्बुजं दक्षिणे जातवामेतु नमरुं बीजपूरकं नागाख्यसूत्रनीलाब्जं बिभ्राणं पञ्चविःकरैः सञ्चिन्त्यमूर्तेरुपरि शक्तिमातृविजृम्भनं वह्नाकारोपवर्धेन भावने वह्नतां युजेत् ओम हां ओं शिवाय विद्यादेहाय नमः नेत्रेभ्यो नमः मूलमन्त्रपूर्वकं गुरुपदड्डमार्गेण सद्योजातेन आवाक्य वामदेवेन संस्थाप्य अघोरेण सन्निधाप्य तत्पुरुषेण निरुध्य ईशानेनावकुण्ठ्य निरोधार्घ्यं दत्त्वा स्वामिन् सर्वजगन्नाथ यावत् होमावसानकं तावत् त्वं प्रीतिभावेन वह्नेऽस्मिन् सन्निधिर्भव सुप्रीतो भव सुप्रसन्नो भव वरदो भव प्रसीद प्रसीद इति विज्ञाप्य स्वागतार्घ्यं दत्त्वा हृदयादिकरान्तस्थानेषु हृदयादिमन्त्राण्यस्य मूलेन एकत्वं विभाव्य अस्त्रेण संरक्ष्य कवचेनावकुण्ठ्य मूलेन धेनुमुद्रां प्रदर्श्य वौषणन्तमूलेन महामुद्रया परमीकृत्य पञ्चमुखी मुद्रां प्रदर्श्य सहृदा नमोन्तेन पाद्यं सुधान्तेन आचमनं
स्वाहान्तेन अर्घ्यं दत्त्वा मानसाभिषेकं विधाय अर्घ्योदकबिन्दुना संस्नाप्य सूक्ष्मवासा निवर्ज्य चन्दनाक्षतपत्रपुष्पैः मनसा भक्त्या च निवेद्य आत्मतत्त्वाधिपतये शिवाय नमः विद्यादित्वाधिपतये शिवाय नमः शिवदत्त्वाधिपतये शिवाय नमः इण्डादिभिः दामादिभिरलङ्कृत्य अस्त्रेण घण्टां वादयन् मनोरथमुद्रां प्रदर्श्य लयस्थाने ओं हों ईशानमूर्धादिभ्यो नमः पार्श्वे मनोन्मन्यासनाय नमः मनोन्मणिमूर्तये नमः मनोन्मन्ये नमः आवाक्य आवाहनाधिकं विधाय अर्घ्यं दत्त्वा भोगांगं प्रार्थ्य प्रथमावरणे ओं ओं ईशानमूर्धाय नमः ओं ह्रीं तत्पुरुषवक्त्राय नमः ओं हूं अघोरहृदयाय नमः ओं ह्रीं वामदेवज्ञाय नमः सद्योजातमूर्तये नमः ओं हूं नेत्रेभ्यो नमः ओं महामृदयाय नमः ओं ह्रीं शिरसे नमः ओं हूं शिखाय नमः ओं ह्रीं कवचाय नमः ओं सहस्राय नमः संपूज्य द्वितीयावरणे अनन्ताय नमः सूक्ष्माय नमः शिवोत्तमाय नमः एकनेत्राय नमः एकरुद्राय नमः त्रिमूर्तये नमः श्रीकण्ठाय नमः शिखण्डिने नमः तृतीयावरणे नन्दिने नमः महाकालाय नमः भृङ्गिने नमः विनायकाय नमः वृषभाय नमः स्कन्दाय नमः देव्यै नमः चण्डेश्वराय नमः चतुर्थावरणे इन्द्राय नमः अग्नये नमः यमाय नमः निरुद्धये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः विष्णवे नमः पञ्चमावरणे वज्राय नमः शक्तये नमः दण्डाय नमः खड्गाय नमः पाशाय नमः ध्वजाय नमः गदाजी नमः त्रिशूलाय नमः पद्माय नमः चक्राय नमः सर्वालङ्कारभूषिताय ओं हां हों कपिलेश्वर शिवाय नमः इत्यभ्यर्च्य कुम्भयागाग्निशिवै आत्मना सह नाडीं सन्धाय नाडीसन्धानार्थं मूलेन आहुतिं हुत्वा मंत्रदर्पणार्थं विशेषदर्पणार्थं देशापादने कालापादने दुर्निमित्त शांति सुनिमित्तापादने हेतवे मूलमन्त्रेण यथाशक्तिवारं हुत्वा दशांशतो संहिता मन्त्रीश्च हुत्वा ओं हों ईशानमूर्धादिभ्यः स्वाहा ततः मंत्राणां दर्पणदीपने विदद्यात् ओं हां हों कपिलेश्वर शिवाय स्वाहा ओं हों ईशानमूर्धाय स्वाहा ह्रीं तत्पुरुषवक्त्राय स्वाहा ओं अघोरहृदयाय स्वाहा ओं ह्रीं वामदेवज्ञाय स्वाहा ओं हं सद्योजातमूर्तये स्वाहा ओं हां हृदयाय स्वाहा ओं ह्रीं शिरसे स्वाहा ओं हूं शिखाजी स्वाहा ओं ह्रीं कवचाय स्वाहा ओं हौं नेत्रेभ्यः स्वाहा ओं सहस्राय स्वाहा आहुतित्रयेन दीपनम् ओं हां हों कपिलेश्वर शिवाय हुं फट् ओं हों ईशानमूर्धाय हुं फट् ओं ह्रीं तत्पुरुषवक्त्राय हुं फट् ओं हुं अघोरहृदयाय हुं फट् ओं ह्रीं वामदेवगुह्याय हुं फट् ओं हं सद्योजातमूर्तये हुं फट् ओं हां हृदयाय हुं फट् ओं ह्रीं शिरसे हुं फट् ओं हूं शिखाजी हुं फट् ओं ह्रीं कवचाय हुं फट् ओं हौं नेत्रेभ्यो हुं फट् ओं महस्त्राय हुं फट् पूर्णां दत्त्वा चरुम् अभिगार्य चरु निरीक्षण प्रोक्षण ताडन अभ्युक्षणादि चतुर्भिः संस्कारैः संस्कृत्य तप्ताभिकारं शीताभिकारं कृत्वा ओं मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माद्धीर्गावो भवन्तु नः मधु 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 संहितजाभिमन्त्रय सम्पादाहुतिं हुत्वा स्तण्डिलस्थ देवाय निवेद्य सूर्यादि परिवृत देवतानां च निवेद्य वन्यस्थ निवेदनार्थं होमयेत् हगुंशुदिशद्वसुरन्तरिक्षसद्धोदावे दिशदथितिर्दुरो नसत् नृषद्वरसधृतसद्यो मसदब्जा गोजार्तजा अद्रजार्तं बृहत् ओं हां हों कपिलेश्वर शिवाय स्वाहा ओं हां हों कपिलेश्वर शिवाय स्वाहा ओं हां हों कपिलेश्वर शिवाय स्वाहा ओं ह्रीं मनोन्मन्यै स्वाहा ओं सों ईशानमूर्धादिभ्यः स्वाहा प्रथमावरणादि पंचमावरणदेवताभ्यः स्वाहा इति हुत्वा चरुहवन प्रायश्चित्तार्थम् अस्त्रमन्त्रेण आहुति दशकं हुत्वा ओं अह अस्त्राय स्वाहा अन्ते पूर्णां दत्त्वा वह्निमध्ये पूजयेत्। ओं नमो भगवते महादेवरुद्राय नमः। ओं नमो भगवते हररुद्राय नमः। ओं नमो भगवते रुद्ररुद्राय नमः।
ఓం నమో భగవతే శంకరరుద్రాయ నమః. ఓం నమో భగవతే నీలలోహితరుద్రాయ నమః. ఓం నమో భగవతే ఈశానరుద్రాయ నమః. ఓం నమో భగవతే విజయరుద్రాయ నమః. ఓం నమో భగవతే భీమరుద్రాయ నమః. ఓం నమో భగవతే దేవదేవరుద్రాయ నమః. ఓం నమో భగవతే భవోద్భవరుద్రాయ నమః. ఓం నమో భగవతే కపాలీశరుద్రాయ నమః. ఆహుతిత్రయం హునేద్. ఓం నమో భగవతే మహాదేవరుద్రాయ స్వాహ. ఓం నమో భగవతే హరరుద్రాయ స్వాహ. ఓం నమో భగవతే రుద్రరుద్రాయ స్వాహ. ఓం నమో భగవతే శంకరరుద్రాయ స్వాహ. ఓం నమో భగవతే నీలలోహితరుద్రాయ స్వాహ. ఓం నమో భగవతే ఈశానరుద్రాయ స్వాహ. ఓం నమో భగవతే విజయరుద్రాయ స్వాహ. ఓం నమో భగవతే భీమరుద్రాయ స్వాహ. ఓం నమో భగవతే దేవదేవరుద్రాయ స్వాహ. ఓం నమో భగవతే భవోద్భవరుద్రాయ స్వాహ. ఓం నమో భగవతే కపాలీశరుద్రాయ స్వాహ. విశేషతః శ్రీ కపిలేశ్వర స్వామినః నిగ్రహానుగ్రహ పరమశక్తి చైతన్య స్థైర్యార్థం మూర్తి సాన్నిధ్యార్థం లోకక్షేమార్థం స్వాహాంతమూలేన యావశక్తిర్హునేద్. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः శ్రీదసాదనం. నమः సోమాయ చ రుద్రాయ చ నమः తామ్రాయ చ అరుణాయ చ నమः శంగాయ చ పశుపతయే చ నమః ఉగ్రాయ చ భీమాయ చ నమో అగ్రే వధాయ చ దూరే వధాయ చ నమో హంతే చ హీయసే చ నమో వృక్షేభ్యో హరికేశేభ్యో నమస్తారాయ నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ నమస్తే ధ్యాయ చ కూల్యాయ చ నమః పార్యాయ చ వార్యాయ చ నమః ప్రదరణాయ చోత్తరణాయ చ నమః ఆతార్యాయ చ లాద్యాయ చ నమః షష్ఠ్యాయ చ భేన్యాయ చ నమః సిగత్యాయ చ ప్రవాహ్యాయ చ స్వాహా. एकाच मे तिस्रश्च मे पञ्चच मे सप्तच मे नवच मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुमश्च मूर्धा च यश्नियश्चान्द्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा. देवहोर्मनुर्यज्ञैर्बृहस्पतिरक्तामधानि जगोरिराज्ञश्वे देवासो गवाच पृथिवीमा धर्मामाहिंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगो शुश्रूषेण्यां मनुष्येभ्यस्तं देवावन्तु शोभायै पितरो नुमदन्तु. शान्ति शान्ति शान्ति. नमः पार्वतीपतये हर हर महादेव. सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो स्वाहा. तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् स्वाहा. अघोरेभ्यो सघोरेभ्यो घोरघोरतरेभ्यः
सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः स्वाहा वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः स्वाहा सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वमां भवोद्भवाय नमः स्वाहा नमो वह्किरिगेभ्यो देवानागुं हृदयेभ्यः स्वाहा अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि स्वाहा या ते रुद्रशिवा तनोरघोरा पापकाशिनी तजानस्तनुवासन्तवया गिरिशन्ताभिजागसि स्वाहा अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषगे अनेकश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः स्वाहा त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा प्रमुञ्चधन्वनस्त्वमुभयोरात्निजोर्जाम् याश्च देहस्तैषवपरादा भगवो वपत् स्वाहा नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतय उमापतये पशुपतये नमो नमः स्वाहा ॐ व्योमव्यापिने व्योमरूपाय सर्वव्यापिने शिवाय अनन्ताय अनाथाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठ संस्थिताय नित्यं योगिने ध्यानाहाराय ॐ नमः शिवाय सर्वप्रभवे शिवाय ईशानमूर्धाय पुरुषवक्त्राय अघोरहृदयाय वामदेवगुह्याय सद्योजातमूर्तये ॐ नमो नमः गुह्यादिगुह्याय गोप्त्रे अनिधनाय सर्वविद्याधिपाय सर्वयोगाधिगताय ज्योतिरूपाय परमेश्वरपराय छेदनाच्छेदन व्योमिन् व्योमिन् व्यापिन् व्यापिन् अरूपिन् अरूपिन् प्रथम प्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनग्ने अधूम अभस्म अनादे नाना नाना दूधो दूधो ॐ भूः ॐ भुवः ॐ सुवः अनिधन निधन निधनोद्भव शिव सर्व परमात्मन् महेश्वर महादेव सद्भावेश्वर महातेजः योगाधिपते मुञ्च मुञ्च प्रमथ प्रमथ सर्व भव भव भवोद्भव सर्वभूत सुखप्रद सर्वसान्निध्यकर ब्रह्म विष्णु रुद्र पर अनर्चित अनर्चित असंस्कृत संस्कृत पूर्वस्थित पूर्वस्थित साक्षिन् साक्षिन् तुरु तुरु पतंग पतंग पिंग पिंग ज्ञान ज्ञान शब्द शब्द सूक्ष्म सूक्ष्म शिव सर्व सर्वद ओम नमो नमः कपिलेश्वर शिवाय ओम नमो नमः स्वाहा ओम होम ईशानमूर्धाय स्वाहा ओम तत्पुरुषवक्त्राय स्वाहा ओम होम अघोरहृदयाय ओम स्वाहा ह्रीं वामदेवगुह्याय ओम स्वाहा सद्योजातमूर्तये स्वाहा ओम मृदयाय ओम स्वाहा ह्रीं शिरसे स्वाहा ओम ओम शिखाजी ओम स्वाहा ह्रीं कवचाय स्वाहा ओम नेत्रेभ्यः ओम स्वाहा सहस्राय स्वाहा समस्त प्रायश्चित्तार्थं योनातिरिक्तदोषशान्त्यर्थम् अस्राहुतिर्हुनेद् ओम शिवास्त्राय हुं फट् स्वाहा ओम स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनरूप तनरूप चड प्रजट प्रजट गह गह वम वम बन्धज बन्धज घातय घातय अघोरास्त्राय हुं फट् स्वाहा ओम श्रीं पं शुं हुं फट् पाशुपदास्त्राय स्वाहा ओम ह्रीं कृष्णवाससे सिंहवदने महावदने महाभैरवी सर्वशत्रुकर्म विध्वंसिनी परमन्त्रच्छेदिनी
सर्वभूतदमनि सर्वभूतान् बन्ध बन्ध सर्वविघ्नान् छिन्धि छिन्धि सर्वव्याधीन् निगृन्द निगृन्द सर्वदुष्टान् भक्ष भक्ष ज्वालाजिह्वे करालभक्त्रे करालदंष्ट्रे प्रत्यङ्ग्रे क्षं ह्रीं नमोऽस्तु ते ॐ स्वाहा शं शुरिकास्त्राय हुं फट् स्वाहा व्योमव्योमाय विद्महे सूक्ष्म सूक्ष्माय धीमहि अन्नः सूक्ष्म प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा तन्महेशाय विद्महे वाक्विशुद्धाय धीमहि तन्नः शिव प्रचोदयात् स्वाहा हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा ॐ गिरिगिरिकुमारिके स्वाहा ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः स्वाहा सप्तते अग्ने समितः सप्त जिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यन्ति सप्तयोनिरावृणस्व घृतेन ॐ नमो भगवते महादेव रुद्र हर रुद्र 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 शङ्कर रुद्र नीललोहित रुद्र जीशान रुद्र विजय रुद्र भीम रुद्र देवदेव रुद्र भवोद्भव रुद्र कपालीश रुद्राख्य एकादश रुद्र स्वरूपाय अखिलाण्डकोटि ब्रह्माण्ड नायकाय कपिलेश्वर परशिवाय स्वाहा ओम पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ हां हौं कपिलेश्वर शिवाय वौ पुनः पूर्णां गत्वा आचमन चन्दन ताम्बूलं समर्प्य ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं वनिशान अमुं वनिशान सर्वं वनिशान होमसङ्ख्यां जप्त्वा होमरक्षां गृहीत्वा गुह्यादिगुह्यगोप्तात्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देव त्वत्प्रसादात् महेश्वर समर्प्य प्रार्थ्य अपराधसहस्राणि क्रियन्ते हर्निशं भज दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर आराधितो मनुष्यैस्त्वं सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वां मां गृहाण महेश्वर सर्वं श्री कपिलेश्वर स्वामिनः दिव्यकमलचरणारविन्दार्पितमस्तु सर्वं शिवार्पणमस्तु बृहत्सामक्षत्रवृत् वृद्धवृष्णिजं दृष्टुभौ च सुभितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमितं वातेन सहरेण रक्षां धारय ॐ सोमो वा एतस्य राज्यमाधत्ते राज्यं वैराज्यं पारमेश्यं राज्यं महाराज्यमाधिपत्यं हर नमः पार्वतीपतये हर हर महादेव हर ॐ